निशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः अनुस्तुप्छन्दः श्रीसीतारामचन्द्रो देवता सीताशक्तिः श्रीमद्धनुमानकीलकं श्रीरामचन्द्रप्रीतर्थे श्रीरामरक्षास्तोत्रजपे विनियोगः ध्यायेदजानुबाहुं धृतसरदनुष्यं बद्धपद्मासनस्तं पीतं वासुवसाननं नमकमलदलस्पर्धिनेत्रं प्रसन्नं वामाकारूढसीतामुखकमलमिलल्लोचनं निराधाभं नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्सरं एक पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतूर्णधनुर्भाणिपाणिं नक्तञ्चरान्तकम् स्वलीलया जगत्पातु माविर्भूतुमजं विभुं रामरक्षां पटेत्पाज्ञः पापाग्निं सर्वकामदां शिरो मे राघव पातु भालं दशरथात्मज कौसल्यो पातु विश्वामित्रं प्रियं श्रुति घ्राणं पातु मुखत्रात मुखं सौमित्रिवत्सला जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु बुच्छो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्नेजिता मध्यम पातु करध्वंसी नाभिं जाम्बुवदाश्रया सुग्रीवेशा कटी पातु शक्तिनीहनुमत्प्रभु उरो रघोत्तमः पातु रक्षः जानुनी सेतुक्रत्पातु जङ्गे दशमुकान्तक पादो विभीषणशीदः पातु रामोऽकिलमुपु एतां रामबलोपेतां रक्षां यः सुकृतिपटेत् स चिरायुहि सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम पद्मचारिणः न दष्टिमपि शक्तास्ते रक्षितं रामनामभि रामेति रामभद्रेति राम रामचन्द्रेति वा स्मरं नरो न ना लिप्यते पापैरे भक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रिणा रामनाम्ना विलक्षितं यः कण्ठधारे तस्य करस्ता सर्वसिद्धया वज्रपञ्जरनामेदं यो रामकौचं स्मरेत् अव्यावताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षां मिमां हर तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिक आरामः कल्परक्षाणां विरामः सकलापदाम् अविराम श्रीलोकानां रामः श्रीमान्सनः प्रभो तरणौ रूपसम्पन्नौ सुकुमारो महाबलो पुण्डरीक्षविशालाक्षौ चिरकृष्णजिनाम्बरो फलमूलासिनो दातो तपसो ब्रह्मचारिणो पुत्रो दशरथतैस्तो भ्रातरौ रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुस्मृतां रक्षकुलनियन्तारोत्रायेतां नो रघोत्तमाम् अत्तसज्जधनुषा विशुस्प्रसावक्षा या सुगनिसङ्गिसङ्गिनो संगी रक्षणाय मम रामलक्ष्मणाव्रत सदैव गच्छताम् सन्नद्कवची कड्गी चापभाणधरो युवा गच्छन्मनोरथोऽस्माकं रामा पातु सलक्ष्मणः रामो दाशरथीशोरो लक्ष्मणानुचरो बली काकुच्छपुरुषपूर्णः कौशल्यो रगोत्तमाेदान्तवेदो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमानप्रमेयपराक्रमः इत्येतानि जपनित्यं मद्भक्तश्रद्धयान्वितम् अश्वमेधादिकपुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाम दिवैरेण ते संसारिणो नरः रामं लक्ष्मणपूरजं रघुवरं सीतापतिसुन्दरम् काकुच्यं करुणावर्णगुणनिधं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनियं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं गोकुलतुलकं रघुवरं वणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथय नातायता पति नम श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकृच राम श्रीराम राम शरण भुवराम राम श्रीरामचंद्रचरण मनस स्मरा श्रीरामचंद्रचर वत्सृृणाम श्रीरामचंद्रचरण शिषा नमा श्रीरामचंद्रचरण शरण प्रपद्ये माता रामचंद्र स्वामी मत्सकार रामचंद्र सर्वस्वमे रामचन्द्रोदयालुर्ज्ञानं ज्ञानं जाने न जाने दक्षिणे लक्ष्मणो यस्य वामी तु जनकात्मजा पुरुतो मारुतीरस्य तमुन्दे रघुनन्दनं लोकाभिरामं रणरङ्गवीरं राजीवनेत्रम्